मत्तरोगशिरोपरि स्थितनृत्यमानपदाम्बुजं भक्तचिन्तितसिद्धिकालविचक्षणं कमलेक्षणं भुक्तिमुक्तिफलप्रदं भुवि पद्मजाच्युतपूजितं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। वित्तदप्रियमर्चितं कृतकृशातिव्रतपोवृतैः भुक्तिकामिभिराश्रितैः मुहुर्मुनिभिः दृढमानसैः मुक्तिदं निजपादपङ्कजसक्तमानसयोगिनां दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। कृत्यदक्षमखाधिपं वरवीरभद्रगणेन वै यक्षराक्षसमर्त्यकिन्नरदेवपन्नगवन्दितं रत्नभुगणनादमृद्भ्रमरार्चिताङ्घ्रिसरोरुहं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। नक्तनादकलाधरं नगजापयोधरमण्डलं लिप्तचन्दनपङ्ककुङ्कुममुद्रितामलविग्रहं शक्तिमन्तमशेषसृष्टिविधानकेशकलं प्रभुं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। रक्तनीरजतुल्यपादपयोजसन्मणिनूपुरं बन्धनत्रयभेदपेशलपङ्कजाक्षशिलीमुखं हेमशैलशरासनं मृदुषिञ्जिने कृतदक्षकं दक्षिणामुखमाश्रये मम सर्वसिद्धिदमीश्वरम्। यः पठेच्च दिने दिने स्तव पञ्चरत्नमुमापते पुरातले मया कृतं निखिलागममूलमहानलं तस्य पुत्रकलत्रमित्रधनानि सन्तु कृपाबलात् ते महेश्वर शङ्कराखिल विश्वनायक शाश्वत। इति श्री दक्षिणामूर्ति पञ्चरत्नस्तोत्रं सम्पूर्णम्।